सरस्वती नृत्यतुवाचि मे सदा स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। अद्य वयं जुलै मासस्य 9मे दिनाङ्के एकविंशत्यधिकद्विसहस्रतमे वर्षे अष्टम्यां कक्षायां संस्कृतं पठन्तः स्मः। अष्टमी कक्षायाः संस्कृतपाठ्यपुस्तकस्य नाम रुचिरा तृतीयो भागः वर्तते। अत्र तृतीयः पाठः डिजि भारतम् अस्ति। अद्य वयं डिजि भारतम् इति पाठस्य अभ्यासम् अग्रे पठामः। पूर्वतनकक्षायाम् अस्माभिः अभ्यासचतुष्टयं पठितम् आसीत्। अद्य वयं ततः अग्रे अभ्यासं पठामः। प्रथमः अभ्यासः अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखत इति सम्पन्नम्। द्वितीयः अभ्यासः अधोलिखितान् प्रश्नान् पूर्णवाक्येन उत्तरत इत्यपि सम्पादितम्। तृतीयः अभ्यासः रेखाङ्कितपदान्यधिकृत्य प्रश्ननिर्माणं कुरुत एतदपि स्पष्टरूपेण ज्ञातम्। अत्र चतुर्थाभ्यासे विशेषणमेलनं करणीयम् आसीत्। विशेषणं विशेष्यं च अत्र कश्चन दोषः आसीत्, तच्च अस्माभिः सम्यक् सम्पादितम्। My dear students, as I told you, Visheshya Visheshana always will be in the same Linga Vibhakti Vachana. By print mistake, some mistakes were there. We have thoroughly corrected them. Please write as corrected. Please don't search as it is given here. अस्तु, पंचमः अभ्यासः अधोलिखितपदयोः सन्धिं कृत्वा लिखत। पदस्य अस्य पदस्यास्य सवर्णदीर्घसन्धिः। यथा पुस्तकादिकम् आलयः, पुस्तकालयः इति लिखामः। स्य अनन्तरम् एका रेखा लेखनीया, तेन आ भविष्यति। पदस्यास्य तालपत्र अधिकम् उपरि, तालपत्रोपरि गुणसन्धिः भवति। यथा सूर्यादिकम् उदयः, सूर्योदयः। परादिकम् उपकारः, परोपकारः भवति। एवं तालपत्र अधिकम् उपरि, तालपत्रोपरि उकारः ओत्वं प्राप्नोति। आ उ मिलित्वा ओ भवति। च अधिकम् अतिष्ठत्। च इत्यत्रापि अकारः अस्ति, अतिष्ठत इत्यत्रापि अकारः अस्ति। आ अधिकम् आ भवति। चातिष्ठत् सवर्णदीर्घसन्धिः। कर्गद अधिकम् उद्योगे, कर्गद अधिकम् उद्योगे। आ अधिकम् उ ओ भवति। यथा तालपत्र आ अधिकम् उ ओ भवति, एवमेव आ अधिकम् उ ओ भवति। कर्गदोद्योगे, कर्गदोद्योगे। क्रय अधिकम् अर्थम्। अत्रापि क्रय अ अस्ति, अर्थम् इत्यत्र अ अस्ति। अ अधिकम् आ भवति। क्रयार्थं सवर्णदीर्घसन्धिः। इति अधिकम् अनयोः, इति अधिकम् अनयोः। अत्र इ अस्ति, अत्र आ अस्ति। ई स्थाने य भवति, यण् सन्धिः। इत्यनयोः प्रति अधिकम् एकः प्रत्येकः, प्रति अधिकम् आगमनं प्रत्यागमनम् इतिवत्। इति अधिकम् अनयोः, इत्यनयोः यण् सन्धिः। उपचार अधिकम् अर्थम्। अ अधिकम् अ समानम् आम्, उपचारार्थम्। यथा पदस्यास्य चातिष्ठत इत्यत्र एवम् उपचारार्थं सवर्णदीर्घसन्धिः भवति। पुनरेकवारं वदामि। पदस्य अधिकम् अस्य समानं पदस्यास्य। तालपत्र अधिकम् उपरि समानं तालपत्रोपरि। च अधिकम् अतिष्ठत समानं चातिष्ठत।
कर्गद अधिकम उद्योगे समानम कर्गदोद्योगे, क्रय अधिकम अर्थम समानम क्रयार्थम, इति अधिकम अनयोः समानम इत्यनयोः, उपचार अधिकम अर्थम उपचारार्थम। एवं अस्माभिः एतेषां सन्धिः सम्पादिता। तदनन्तर अभ्यासः अस्ति, उदाहरणम् अनुसृत्य अधोलिखितेन पदेन लघुवाक्यनिर्माणं कुरुता। प्रथमं शब्दस्य ज्ञानम् आवश्यकम्. Look at the example and with the help of given words you have to make your own small sentences. यथा जिज्ञासा, जिज्ञासा मम मनसि वैज्ञानिकानां विषये जिज्ञासा अस्ति. जिज्ञासा क्यूरियस टू नो, जिज्ञासा ज्ञातुम् इच्छा, जिज्ञासा मम मनसि वैज्ञानिकानां विषये जिज्ञासा अस्ति. I want to know about the scientist. आवश्यकता, necessity, आवश्यकता. इदानीं समाजे सामाजिक अन्तरस्य आवश्यकता अस्ति. करोना कालः खलु, समाजे सामाजिक अन्तरस्य आवश्यकता अस्ति. छात्राणां गृहेषु एव वासस्य आवश्यकता अस्ति. Necessity. It is compulsory. It is better that you maintain the social distance. In the society, it is very necessary that everybody should maintain the social distance. Avashyakata. You can make your own. Mama ekasyaha lekhanyaha avashyakata asti. Sarvesham सद्बुद्धेः आवश्यकता अस्ति. अवगतम्? एवं. सामग्री, सामग्री नाम वस्तु. सामग्री. अहं शनिवासरे सामग्रीम् आनयितुं बहिः गच्छामि. मम समीपे चित्रलेखनस्य सामग्री अस्ति. भोजनालये भोजनसामग्री भवति. Understood? वस्तूनि, the things. पर्यावरणसुरक्षा, पर्यावरणसुरक्षा सर्वेषाम् आद्यं कर्तव्यं. पर्यावरणसुरक्षा सर्वेषाम् आद्यं कर्तव्यम्. एन्विरान्मेण्टल् प्रोटेक्शन्. सर्वकारः पर्यावरणसुरक्षा करोति, सुरक्षां करोति. अस्माकं विद्यालये पर्यावरणसुरक्षा सर्वदा क्रियते. विश्रामगृहम्. विद्यालयस्य समीपे एकं विश्रामगृहम् अस्ति. विद्यालयसमीपे एकं विश्रामगृहम् अस्ति. अहं विश्रामगृहं गन्तुम् इच्छामि. Like that, simple sentences you can make. Guest house. आवश्यकता, necessity, सामग्री, things, पर्यावरण सुरक्षा, environmental protection, विश्रामगृहं, guest house. सप्तमः अभ्यासः, उदाहरणानुसारं कोष्टकप्रदत्तेषु पदेषु चतुर्थी विभक्तिं प्रयुज्य रिक्तस्थानपूर्तिः कुरुता.
So you should know that these words belong to which linga. Then you can write their chaturthi vibhakti. Yatha dash dhanam dadatu भिक्षुकाय धनम ददातु. भिक्षुक शब्द से चतुर्थी विभक्ति भिक्षुकाय. डैश पुस्तकम देहि छात्राय पुस्तकम देहि. You can write give book to the student or छात्रेभ्यः पुस्तकं देहि. चतुर्थी विभक्तो किं भवति? छात्राय छात्राभ्यां छात्रेभ्यः. गिव बुक्स फॉर स्टूडेंट्स बहुवचनेपि छात्रेभ्यः इति लिखितुं शक्यते. बट यू शुड नो हाउ टू यूज देम. सम प्लेसेस you cannot use the bahuvachana, some place you cannot use the ekavachana. aham dash vastrani dadami. aham निर्धन चतुर्थी विभक्ति निर्धनाय वस्त्राणि ददामि अथवा निर्धनेभ्यः वस्त्राणि ददामि. द्वयम् अपि शुद्धं. निर्धनयोः निर्धनाय निर्धनाभ्यां निर्धनेभ्यः निर्धनाभ्यां वस्त्राणि ददामि इत्यपि शुद्धमेव. डैश पठनं रोचते. लता. लता आकारान्त स्त्रीलिंगे अस्ति, तस्मात् लतायै. लतायै पठनं रोचते. रमेशः डैश अलम. Alam, you should be very careful. Alam is meaning of to or capable. Here, when it is used in the Chaturthi Vibhakti, it is the meaning is capable. Rameshaha Sureshaya alam. To defeat Suresh, Ramesh is enough. Yatha Duryodhanaya Bhimaha alam. Bhimaha Duryodhanaya alam. Avagatam? Evam. Dash namaha. This is very, very important. When namaha shabda comes, we must use Chaturthi Vibhakti. That's why we say Ganeshaya namaha, Shivaya namaha. Then अत्र किं भवति? अध्यापक इति दत्तमस्ति. अध्यापकाय नमः इति लेखनीयम्. सरस्वत्यै नमः, शारदायै नमः इति स्त्रीलिङ्गे प्रयुज्यते. पुनरेकवारं पश्यामः. छात्राय पुस्तकं देहि. अहं निर्धनाय वस्त्राणि ददामि. लतायै पठनं रोचते. रमेशः सुरेशाय अलम्. अध्यापकाय नमः. यदि गुरुः अस्ति चेत् गुरवे नमः इति लेखनीयम्. एवम् एतस्य पाठस्य अभ्यासः अद्य अस्माभिः सम्पादितः अस्ति. यद्यपि समयः अस्ति, इतोपि महान् समयः अस्ति, एकवारं पुनरेकवारं भवतां सौकर्यार्थम् अहं सम्पूर्णं पाठं पठिष्यामि. अद्य सम्पूर्णविश्वे डिजिटल इंडिया इत्यस्य चर्चा श्रूयते. अस्य पदस्य कः भावः इति मनसि जिज्ञासा उत्पद्यते. कालपरिवर्तनेन सह मानवस्य आवश्यकतापि परिवर्तते. प्राचीनकाले ज्ञानस्य आदानप्रदानं मौखिकम् आसीत्. विद्या च श्रुतिपरम्परया गृह्यते स्म. अनन्तरं तालपत्रोपरि भोजपत्रोपरि च लेखनकार्यम् आरब्धम्. परवर्तिनि काले कर्गदस्य लेखन्याः च आविष्कारेण सर्वेषामेव मनोगतानां भावानां कर्गदोपरि लेखनं प्रारब्धम्. टङ्कणयन्त्रस्य आविष्कारेण तु लिखिता सामग्री टङ्किता सति बहुकालाय सुरक्षिता अतिष्ठत्. वैज्ञानिकप्रविधेः प्रगतियात्रा पुनरपि अग्रे गता. अद्य सर्वाणि कार्याणि
सङ्गणकनामकेन यन्त्रेण साधितानि भवन्ति। समाचारपत्राणि, पुस्तकानि च कंप्यूटर् माध्यमेन पठ्यन्ते, लिख्यन्ते च। कर्गदोद्योगे वृक्षाणाम् उपयोगेन वृक्षाः कर्त्यन्ते स्म, परं सङ्गणकस्य अधिकाधिकप्रयोगेण वृक्षाणां कर्तने न्यूनता भविष्यति इति विश्वासः। अनेन पर्यावरणसुरक्षायाः दिशि महान् उपकारो भविष्यति। अधुना आपणे वस्तुक्रयार्थं रूप्यकाणाम् अनिवार्यता नास्ति। डेबिट् कार्ड्, क्रेडिट् कार्ड् इत्यादयः सर्वत्र रूप्यकाणां स्थानं गृहीतवन्तः। वित्तकोशस्य, ब्याङ्कस्य चापि सर्वाणि कार्याणि सङ्गणकयन्त्रेण सम्पाद्यन्ते। बहुविधाः अनुप्रयोगाः आप् मुद्राहीनाय विनिमयाय कैश्लेस् ट्रान्साक्षन् सहायकाः सन्ति। कुत्रापि यात्रा करणीया भवेत्, रेल् यानयात्रापत्रस्य, वायुयानयात्रापत्रस्य अनिवार्यता अद्य नास्ति। सर्वाणि पत्राणि अस्माकं चलदूरभाषायन्त्रे ईमेल् इति स्थाने सुरक्षितानि भवन्ति, यानि सन्दर्श्य वयं सौकर्येण यात्रायाः आनन्दं गृह्णीमः। चिकित्सालयेपि उपचारार्थं रूप्यकाणाम् आवश्यकताद्य नानुभूयते। सर्वत्र कार्ड् माध्यमेन, ई-बैङ्क् माध्यमेन शुल्कं प्रदातुं शक्यते। तद्दिनं नातिदूरं यदा वयं हस्ते एकमात्रं चलदूरभाषायन्त्रमादाय सर्वाणि कार्याणि साधयितुं समर्थाः भविष्यामः। वस्त्रपुटके रूप्यकाणाम् आवश्यकता न भविष्यति। पास्बुक्, चेक्बुक् इत्यनयोः आवश्यकता न भविष्यति। पठनार्थं पुस्तकानां, समाचारपत्राणाम् अनिवार्यता समाप्तप्राया भविष्यति। लेखनार्थम् अभ्यासपुस्तिकायाः, कर्गदस्य वा नूतनज्ञानान्वेषणार्थं शब्दकोशस्यापि आवश्यकता न भविष्यति। अपरिचितमार्गस्य ज्ञानार्थं मार्गदर्शकस्य, मानचित्रस्य आवश्यकतायाः अनुभूतिः अपि न भविष्यति। एतत् सर्वम् एकेनैव यन्त्रेण कर्तुं शक्यते। शाकादिक्रयार्थं, फलक्रयार्थं, विश्रामगृहेषु कक्षं सुनिश्चितं कर्तुं, चिकित्सालये शुल्कं प्रदातुं, विद्यालये महाविद्यालये चापि शुल्कं प्रदातुं, किं बहुना दानमपि दातुं चलदूरभाषायन्त्रमेव अलम्। डिजिभारतम् इति अस्यां दिशि वयं भारतीयाः द्रुतगत्या अग्रे सरामः। एवं पाठस्य समाप्तिः जाता अस्ति। तदनन्तरं 7 अभ्यासाः। प्रथमः अभ्यासः अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखत। यदि कस्यापि समस्या अस्ति चेत् वाट्सप् द्वारा भवन्तः शङ्कां निवारयितुं शक्नुवन्ति। अनन्तरं द्वितीयः अभ्यासः अधोलिखितान् प्रश्नान् पूर्णवाक्येन उत्तरत इति आसीत्। तृतीयः अभ्यासः रेखाङ्कितपदान्यधिकृत्य प्रश्ननिर्माणं कुरुता इति आसीत्। चतुर्थः अभ्यासः उदाहरणम् अनुसृत्य विशेषणविशेष्यमेलनं कुरुता इति आसीत्। पञ्चम अभ्यासे अस्माभिः सन्धिच्छेदः यत्र कृतः तत्र सन्धिः सम्पादितः अस्ति। चतुर्थ अभ्यासे स्ववाक्यानि रचितानि। सप्तमे अभ्यासे अस्माभिः कोष्टकगतानां शब्दानां चतुर्थी विभक्तेः योजनं कृत्वा वाक्यानि पूर्णतया लिखितानि। एवम् एषः पाठः सुसम्पन्नः वर्तते।
गृहे एव तिष्ठन्तु, स्वस्थाः जीवन्तु, भवतु शुभदिनं, भवतु अनुदिनं। धन्यवादाः।